अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणन् दिव्यानेकोद्यतायुधम् दिव्या अनेकवक्त्रनयनम् अर्धक मुन्देत्र वक्त्रनयनम् अनेकाद्भुत दर्शनम् का दीर्घ बन्तु अद्र आघात अनेकाद्भुत दर्शनम् अनेक दिव्याभरणन् अनेक दिव्या... मेले आघात या दीर्घ दिव्याने कोद्यतायुधम् दिव्याने कोद्य ने को दीर्घ को नंतर अदर मेले आघात दिव्याने कोद्यतायुधम् नोडोण पूर्ति श्लोक मूलगीतया प्रकार अनेक नयनमनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरन् दिव्यगन्धानुलेपनं सर्वाश्चर्यमयन् देवम् ಅನಂತ ವಿಶ್ವತೋ ಮುಖಂ ದಿವ್ಯ ಈ ಚರಣದಲ್ಲಿ ದಿವ್ಯ ದಿ ಮೇಲೆ ಆಘಾತ ಮಾ ಮತ್ತೆ ಯ ಇವೆರಡು ಅಕ್ಷರಗಳ ಮೇಲೆ ಕೂಡ ಆಘಾತ ಬರಬೇಕು ದಿವ್ಯ ಧರನ್ ಧ ಮಹಾಪ್ರಾಣ ರಸ್ವ दिव्यमाल्याम्बरधरन् दिव्यगन्धानुलेपनम् दिव्यगन्धा धा महाप्राण दीर्घ पर दिव्यगन्धानुलेपनं सर्वाश्चर्यमयन् देवं सर्वाश्चर्यमयन् उच्चारणे अनुस्वारणे नीति मय देवम् अनन्तौ विश्वतोमुखम् अनन्तौ इ अनुस्वारद उच्चारणे नासिकाव नासीति अनन्तौ विश्वतोमुखं नोडोण पूर्ति श्लोक मूलगीतया प्रकार दिव्यमाल्याम्बरधरन् दिव्य व्यगन्धानुलेपनं सर्वाश्चर्यमयन्देवमनन्तौ विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि सा स्याद् भासस्तस्य महात्मनः दिवि सूर्य सुदीर्घ सहस्रस्य ह मते स्र मेले आघात दिवि सूर्यसहस्रस्य सहस्रस्य भवेद्युगपदुत्थिता भवेद्युग ವೇದೀರ್ಘ ಬಂದು ನಂತರ ಆಘಾತ ಭವೆುಗಪದುತ್ಥಿತ ಮೇಲೆ ಆಘಾತ ಮುಂದೆ ಅರ್ಧ ತ ಪೂರ್ತಿ ಥಿ ಮಹಾಪ್ರಾಣ ರಸ್ವ ಸಂಯುಕ್ತಕ್ಷರ ಬಂದಿದೆ ಭವೇದ್ಯುಗಪದುತ್ಥಿತ ಯಿ ಭಾ ಸದೃಶಿ ಸಾಶಿ ಯದಿ ಎರಡು ಅಕ್ಷರ ರಸ್ವ ಭಾಸ್ ಸದೃಶಿ ಇಲ್ಲಿ ಸ ಮೇಲೆ ಆಘಾತ ಬರಬಾರ್ದು ಮುಂದಿನ ಸಂಯುಕ್ತ ಅಕ್ಷರದಲ್ಲಿ ಒಂದು ಸ್ವರ ಮತ್ತು ಒಂದು ವ್ಯಂಜನ ಇದ್ದ ಕಾರಣ ಸದೃಶಿ ಈ ರೀತಿ ಬೇಡ ಸ ಮೇಲೆ ಆಘಾತ ಬರಬಾರ್ದು ಯದಿ ಭಾಸ್ ಸದೃಶಿ ಸದೃಶಿ ಈ ರೀತಿ ಬರಬೇಕು ಮುಂದೆ ಸಾ भासस्तस्य महात्मनः भासस्तस्य महात्मनः नोडोण पूर्तिश्लोक मूलगीतया प्रकार दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्याद्भासस्तस्य महात्मनः